पावनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः ओम नमः सतते नमः सततस्पतये नमः सखेनां पुरोगानां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रतसभां मे गोपाय एतसभ्या सभासदः तानिन्द्रियावतः सर्वमायुरुपासदा सर्वेभ्यो श्रीवैष्णवेभ्यो ब्राह्मणेभ्यो भक्तमहाजनेभ्यो नमः अशेषे ये वर्षते भगवत्पादमूले मया समर्पिता इमान् सुवर्णी अल्पीयसीमपि यत्किञ्च दक्षिणा यतोऽथ दक्षिणा स्वीकृत्य श्रीमद्दखिलाण्डकोटि ब्रह्माण्डनायकस्य अखिलेः प्रत्तनीककल्याणगुणगेतादस्य श्रीभगवतः श्री भैरड्डी देवता प्रीत्यर्थम श्री लक्ष्मी वेंकटेश्वर स्वामी देवता प्रीत्यर्थम अक्षराभ्यास पूजा किं कर्म करिष्ये सदमं उद्युक्तानाकर्ताचार्य राजानष्टग्राम यजमान आचार शिष्टवृत्ति परिचारकवर्जनादीन सकल संपत्समृद्धिरस्तु इत्यन गृह्णन्तः भगवन्तः अनुगृह्णामः इति प्रतिवचनं दर्पे स्वसीनो दर्पान् धारयमानः पवित्रवाणी तृप्राणानायम्य आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरं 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 वेंकट नाथार्यः कवितार्किक केसरी वेदांत आचार्य पर्यो में सन्निधत्त सदावृणि गुरुभ्यः तत् गुरुभ्यश्च नमो वाकं वृणीमहे तत्राद्धो दंपति जगदांपति सुशेष भूतेन मया श्रियैः सर्व परिच्छतैः विधातं प्रिय आत्मानं देवः उपक्रमते स्वयं हरि ओम तत्सत् श्री गोविंद गोविंद गोविंदः अद्य श्री भगवतः महापुरुषस्य विष्णोरज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः तृतीय प्रहराद्वे श्री श्वेत वराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे कोञ्चद्वीपे ऐन्द्रखण्डे रमणकवर्षे सप्तसागर परियुते सप्तारण्य परियुते ऊनशकाब्दे उत्तर अमेरिका खंडे चार्लेट नगरे अस्मिन् वर्तमाने व्यवहारिके चन्द्रमानेन अस्य शुभदितौ श्री भगवत आज्ञेय भगवत कैंकर्य रूपं श्रीमन् नारायण प्रीत्यर्थं मम कुमारस्य सकल विद्या पारंगता परिपूर्णता फलसिद्ध्यर्थं श्री महागणपति सरस्वती देवता पूजाख्यम अक्षर अभ्यास पूजाख्यम आचार्य मुखेन कारयिष्ये प्रकृतिस्कुनि पूर्ण देवता ओम ततोष्मकरिष्यामि ओम ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं दादयतां ध्रुवं सुमुहूर्तो सुप्रतिष्ठितमस्तु सुमुहूर्तोऽस्तु आदौ कलशाराधनां च करिष्ये कलशागन्धाक्षतारभ्यश्च ओम तत्पायामि ब्रह्मणा वन्दमानस्य राजा आस्ते यजमानो हविभिः अयेनमाणपूज्यं समहाय प्रवोचे ओम कलशस्य मुखे विष्णुमूले तत्तश्चितो ब्रह्म कुक्षो सादरा सर्वे सप्तदीपो वसुन्धरार्घ्वेदो यजुर्वेद सामवेद अथर्वणः अङ्गैषिता सर्वे आयात् पूजयज्ञाख्यं गरजक्षैरकारका गङ्गे यमुने चैव गोदावरी सरस्वती
नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ॐ भोः सप्तनदीमावाहयामि स्थापयामि पूजयामि। आदौ देवमण्टपानिं प्रोक्ष्य देवं प्रोक्ष्य पूजाद्रव्याणि प्रोक्ष्य आत्मानं च प्रोक्ष्य शेषं विसृज्ये। आदौ निर्विघ्नेन परिसमाप्यर्थं श्रीमहागणपते पूजां च करिष्ये। ओं भद्रं कर्णे विष्णवयावदेवाः भद्रं पश्येमाच्च दिव्यदुष्टाः स्थिरैरङ्गैः स्वस्तिवागुंसस्तनोभिः शशेवदेवतं यदायुः स्वस्ति न इन्द्रो रुद्रश्चवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टरेभिः स्वस्ति न बृहस्पति प्रदातो। ओं शान्ति शान्ति शान्तिः। गणादि पूर्वोच्चार्य वर्णादि सुदन्तम् अनुस्मारपरदः अग्नेऽञ्जरशतं खानेररुद्रम् एकस्ममप्परूपं गकारपोर्वरूपम् अकार मध्यमरूपम् अनुस्वारस्य आन्त्यरूपं बिन्दरोत्तररूपं नादसन्धानं सगन्धया सन्धिः शैषा गणेशविद्या गणकऋषिः इतद्गायत्री छन्दः। ॐ श्री गङ्गगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुरस्तं भाषकं प्रददारदं विप्रामोक्षरक्तं रम्बोदरं शोपकर्णकं रत्नवासदं रत्नगन्धां रक्ताङ्गं रत्नपुष्पैषु पूजितं भक्तानुगं देवं जगत्कारणवर्चतम् आविर्भूतं दुर्जाज्ञं पुरुषात्मकम् एवं ध्यायोत्यं स योगिनां परः। ॐ नमो रातपतये नमो गणपतये नमः प्रदपते नमस्ते स्थलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। अस्मिन् बिम्बे ॐ भोः महागणपतिम् आवाहयामि। ॐ भुवः महागणपतिम् आवाहयामि। ॐ सुवः महागणपतिम् आवाहयामि। ॐ भूर्भुवस्सुवः महागणपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। स्थापयामि स्नानानन्तरम् आचमनीयं समर्पयामि। वस्त्रार्थे उपवीतार्थे आभरणार्थे अलङ्करणार्थे अक्षतानि समर्पयामि। अक्षतानि समर्पयामि। अक्षतानि समर्पयामि। हरिद्राचूर्णं समर्पयामि। ॐ गन्धद्वारां धरां दरुषामित्यवष्टां गणेशने ईश्वरेगं सर्वभूतानां त्वामिहोपक्वये श्रियं दिव्यगन्धान् धारयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। कुङ्कुमसिन्दूराभरणान् समर्पयामि। योपां पुष्पं वेदां पुष्यवां प्रजावान् पशुमान् भवते। चन्द्रमा वा अपां पुष्पं पुष्यवां प्रजावान् पशुमान् भवते। पुष्पमालिकान् समर्पयामि। पुष्पै पूजयामि। ॐ सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णिकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नराजाय नमः। धूमकेतवे नमः। गणाध्यक्षाय नमः। पालचन्द्राय नमः। कुमारगुरवे नमः। ईश्वरपुत्राय नमः। मूषिकवाहनाय नमः। महागणाधिपतये नमः। नामपूजान् समर्पयामि। नामपूजान् समर्पयामि। धूपमर्घापयामि।
समर्पयामि साक्षात् प्रत्यक्षदीपं सन्दर्शयामि यथा भागशः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् महागणाधिपतये नमः कदलीफलं नैवेद्यं समर्पयामि पूगीफलताम्बूलं समर्पयामि हस्तप्रक्षालं पादप्रक्षालं पुनराचमनीं समर्पयामि सर्वोपचारपूजां समर्पयामि उत्तरनीराजनां च करिष्ये ॐ नमो नाथपतये नमो गणपतये नमः प्रदपतये नमस्ते स्थलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः महागणाधिपतये नमः एकार्तिदीपं सन्दर्शयामि दीपानन्दरे आचमनीं समर्पयामि आचमनीयानन्दरे परिमलपत्रपुष्पमालिकां समर्पयामि रक्षां धारयामि नमस्करोमि ओम राजाधिराजाय प्रत्यक्षसायिने नमो वयं वै श्रवणाय कुर्मः स्वमे कामं कामकामाय मह्यं कामेश्वरो वै श्रवणो ददाद कुबेराय वै श्रवणाय महाराजाय नमः महागणाधिपतये नमः वेदोत्तरमन्त्रपुष्पाणि समर्पयामि वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वदा महागणपति देवताभ्यो नमः मनसाविष्ट प्रार्थना नमस्कारं समर्पयामि महागणपतये नमः मनसाविष्ट प्रार्थना नमस्कारं समर्पयामि महागणपतये नमः छत्रं समर्पयामि चाम्रं समर्पयामि मृत्युं समर्पयामि गीतं समर्पयामि वाद्यं समर्पयामि आन्दोलिकं समर्पयामि समस्तराजोपचार भक्तोपचार शक्तोपचार पूजां समर्पयामि अनेन महागणपतये नमः सुप्रीतः सुप्रसन्नवरदा भवन्तु महागणपति प्रसादफलसिद्धिरस्तु महागणपति प्रसादफलसिद्धिरस्तु ओम वनप्राणानायम्य ओम गणपति ओम देवी गायत्री छन्दः प्राणायामे विनियोगं भोः आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरं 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 श्री भवतानुज्ञा श्रीमन्नारायण प्रीत्यर्थम् अक्षराभ्यास सरस्वती पूजा किं कर्म करिष्ये सरस्वती देवतानि प्रार्थना చేసుకోండి పాపకి అన్ని మంచిది కానీ ओम वेदात्मदाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् महादेव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् ओं भोः वाणी हिरण्यगर्भमावाहयामि ओं भुवः वाणी हिरण्यगर्भमावाहयामि ओं सुवः वाणी हिरण्यगर्भमावाहयामि ओं भूर्भुवस्सुवः वाणी हिरण्यगर्भमावाहयामि वाणी हिरण्यगर्भाय नमः स्थापयामि पूजयामि ओम हेक्री स्वामी ओम ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविज्ञानम् अयग्रीवम् उपास्महे ओं भोः हयग्रीवम् आवाहयामि ओं भवः हयग्रीवम् आवाहयामि ओं सुवः हयग्रीवम् आवाहयामि ओं भूर्भुवस्सुवः हयग्रीवम् आवाहयामि स्थापयामि पूजयामि పాపకి మంచిది కంప్లీట్ చేసుకుంటే దేవుడికి ఇంకా పూజలు చేపిస్తుంటాం ఓం హిరణ్యవర్ణాం మరణేం సువర్ణరథశ్చదా చంద్రాం హిరణ్మహేం లక్ష్మీం జాతవేదో మహామహ తామహామమ జాతవేదో లక్ష్మీం మనత కామినీ యస్యాం హిరణ్యం ఇంద్రాయంగామశంభుర్జానహం अश्वमोर्वामलदज्जामश्विनाथप्रदोदिने श्रियं देवेमुपत्वये श्रेमा देवीरुचदा कांशोश्युतामिरण्यप्राकारामाद्रां जलं देन्तुर्प
तर्पयन्तीं पद्मेश्रितां पद्मवर्णां त्वामिह वक्वये श्रियं चन्द्रां प्रभासामिषजाज्ज्वलं दे श्रियं लोके देवदुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मी मेदश्चदां तामृणे आदित्यवर्णे तमसोजिदाता वनस्पतिश्च विश्वरुल्वः तस्य बलादन्तु मायान्तरायात् स भाक्षा लक्ष्मीः अवैतु मां देवसः कीर्तिस्तवनिरातः प्रादद्भूतोऽशिलाश्रेष्ठिं कीर्तिमुद्धिं प्रदातु मे चित्तभासामलान्तेष्टामलक्षेणाशयाम्यः अपोर्संविग्निञ्च सर्वामिङ्गलमे गृहात् गन्धद्वारां धरान्दर्शामित्यपुष्टां ग्रेष्णे ईश्वरेगं सर्वभूतानां त्वामिह वक्वये श्रियं मनसः काममाबोधिं भासस्तवजेमः पशूनां रूपमन्नस्यामहि श्रियतामिसः कर्तमेदप्रिया भूतामयि सम्पददत्तमा श्रियं भासय मे तुले मातरं पद्ममालिने आपश्यगन्धदद्दाने शुद्धेर्दमे गृह इषदेवीं मातरग्श्रियं भासय मे तुले आद्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिने चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो महावः आद्रामकर्णे पुष्टिं सुवर्णां हेममालिने सूर्यां हिरण्महे लक्ष्मीं जातवेदो महावः तामहावजातवेदो लक्ष्मीमनतकामिनी यस्यां हिरण्यं प्रबोधं गावो गाश्वोश्वा इन्द्रयम्बुरुजानहं पद्मप्रिये पद्मने पद्म अस्ते पद्मालये पद्मलदाय दाक्षे विष्णुप्रिय विष्णुमनोलकोदे तत्पादवच्चन्मनि सन्निगत्वा प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते दीनामवित्रेवत् वाग्देव्ये नमः ओं भोः वाग्दे देवताभ्यो नमः हयग्रीवस्वामी देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि पादारविन्द्योः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यम् अर्घ्यं समर्पयामि मुखेः आचमनीयं समर्पयामि स्तपयामि ॐ पोदष्टामयो भुवः स्नानमोर्ध्याददादनः मयेरणाय सक्षते यो वश्यरतमोर्धः तस्य वादयते गणः विशदेरमातुरः तस्मात्तरङ्गमामः यस्सक्षया यजन्मद आपोजनीयता जनः ॐ माप्यायस्वतमेतु ते विश्वदत्सामृष्ट्यं भवामाजस्य सङ्गते क्षीरेणा स्नापयामि ॐ व्याफलवीर्या अपलाः विश्वाः यहास्तवश्वनीः बृहस्पतिप्रचोदयात्साना वञ्चन्दगन्धसः फलाधिकेन स्नापयामि ॐ औपचारिकस्नानान् समर्पयामि वस्त्रार्थे अक्षतानि समर्पयामि उपवीतार्थे अक्षतानि समर्पयामि आभरणार्थे अक्षतानि समर्पयामि अलङ्करणार्थे दिव्यपरिमळगन्धान् धारयामि ॐ गन्धद्वारां दरान्दर्शामित्यपुष्टां ग्रेष्णे ईश्वरेगं सर्वभूतानां त्वामिह वक्वये श्रियं दिव्यगन्धान् धारयामि ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरे नारायणी नमोस्तुते कुङ्कुमसिन्दूराभरणान् समर्पयामि योपां पुष्पं वेद पुष्यवां प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्यवां प्रजावान् पशुमान् भवते पुष्पमालिकान् समर्पयामि पुष्पै पूजयामि ॐ मृगट्ये नमः विकृत्ये नमः विद्याज्ञे नमः सर्वभूतहितप्रदाज्ञे नमः श्रद्धाज्ञे नमः विभूत्ये नमः सरभ्ये नमः परमात्मकाय नमः वाचे नमः पद्मालया नमः पद्मे नमः शुचे नमः स्वाहाज्ञे नमः सुधाज्ञे नमः सुधां धन्ये वरण्ये मोलत्मेत्यपुष्टामा विभावर्ग्ये नमः आदित्ये नमः दीप्ते नमः दीप्तामो दीप्तामसुधामसुधारिण्ये नमः कमलान्मोह कान्तान्मोह कामाक्षे नमः कमलसंभावर्ग्ये नमः अनुग्रहपदान्मोह बुद्धामार्यल्लभाभ्ये नमः शोक्ये नमः मृत्ये नमः दीप्ते नमः लोकशोकविनाशिन्ये नमः धर्मनिलया मङ्गलाम लोकमात्रे नमः पद्मप्रिया नमः पद्मस्तान् नमः पद्माक्षे नमः पद्मसुन्दर्ये नमः पद्मोदवाय नमः पद्ममुखे नमः पद्मनाभप्रिया नमः रमये नमः दिव्ये नमः पद्मिन्ये नमः पद्मकन्या नमः पुण्यविन्दाम सुप्रसन्ना नमः रसामुखे नमः प्रभे नमः चन्द्रवदन्ये नमः चन्द्रे नमः चन्द्रसोदरा नमः चतुर्भुजा नमः चन्द्रोपिण्ये नमः इन्द्रेन्द्रशीतले नमः क्लादन्यं श्रिये नमः
शिवयेन्म शिवकर्येन् सत्यां विमलाम विश्वधन्यं दुष्ट्येम दारिद्र्यनाशिन्येमं वेदवट्टारण्येमं शान्तामं शुक्लमालां भ्राश्रियं भास्कर्येम बिल्वरीरान्मावरारोहांशून्यम सुन्दरामुदारङ्गाम समुद्रतल्यामोञ्जयान्म मङ्गलान्म विष्णुवक्षस्य विष्णुमत्किं प्रसन्नात्येम नारायणस्वाशदान्मं दारिद्र्यं सन्येमं देव्येन्मो सर्वावत्मनिवारण्येमो नवदुर्गान्म महाकाल्येम ब्रह्मा विष्णुशिवात्मकान्म सरस्वत्यै नमः स्तोत्रनामावळे पूजान् समर्पयामि इष्टकाम्यार्थपरिपूर्णता फलसिद्धिरस्तु समस्तसन्मङ्गलानि भवन्तु सरस्वती देवताभ्यो नमः कृपाकटाक्षपरिपूर्णता फलसिद्धिरस्तु ओम दशांगुलो गुग्गुलो धूपः सुगन्धिं च मनोरः कपिलार्घसंयुक्तं धूपोऽयं प्रतिगुह्यतां धूपमर्पयामि साक्षात् प्रत्यक्षदीपं सन्दर्शयामि ओम प्रोक्षणं कृत्वा ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि प्रोक्षणं चेत् धियो यो न प्रचोदयात् सत्यं दत्तेन प्रयुञ्ज्यामि चुप्यन्ति अमृतोपस्सर्वदे स्वः ओम प्राणाय स्वः ज्ञानाय स्वः अपनाय स्वः समनाय स्वः वदनाय स्वः ब्रह्मणे स्वः महागणपतये नमः सरस्वती देवता ब्रह्मदेवता स्वरूपाय सरस्वत्यै नमः हैग्रीदेवताभ्यो नमः गुडानं नैवेद्यं समर्पयामि कदलीफलं नैवेद्यं समर्पयामि काश्मीरफलं नैवेद्यं समर्पयामि भौबीजफलं नैवेद्यं समर्पयामि सर्वोपचारपूजां समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि पुनराचमनीम् आचमनीयं समर्पयामि सर्वोपचारपूजां समर्पयामि उत्तरनीराजनां च करिष्ये ओम तद्विष्णोत्परमं पदकं सदा पश्यन्तदूर्यः दिवेव चक्ररातनं तद्विप्रासो विभञ्जव चक्रवागं दृश्यविन्दते विष्णोर्यः परमं पदम् पर्याप्य अनन्तराजाय सर्वस्तोमोत्करात्तमुत्तमः सर्वस्याप्ते सर्वस्य दत्ते सर्वमेव तेन आप्नोति सर्वं जयते एकार्कदीपं सन्दर्शयामि दीपानन्तराचमनीं समर्पयामि आचमनीयानन्तरे परिमलपत्रपुष्पमालिकान् समर्पयामि रक्षां धारयामि नमस्करोमि यज्ञेन ओम राजाधिराजाय प्रदच्च सायिने नमो वयं वै श्रवणाय कुर्मः शमे कामं कामकामाय मह्यं कामेश्वरो वै श्रवणो ददात कुबेराय वै श्रवणाय महाराजाय नमः सरस्वतीदेवताभ्यो नमः हैग्रीदेवता महागणपतये नमः प्रदक्ष नमस्कारं समर्पयामि सर्वोपचारपूजां समर्पयामि आदौ पुनः पूजां च करिष्ये छत्रं समर्पयामि चाम्रं समर्पयामि मृत्युं समर्पयामि गीतं समर्पयामि वाद्यं समर्पयामि आन्दोलिकं समर्पयामि समस्तलाजोपचार भक्तोपचार शक्तोपचार पूजां समर्पयामि अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युत अनन्त गोविन्देभ्यो नमः कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यज्जत सकलं परस्मै श्रीमन् नारायण इति समर्पयामि सर्वं श्री कृष्णार्पण वासुदेवार्पण अस्तु गुड बाय
ఓం యథాస్థానం ప్రతిష్టాపయామి శోభనార్థే క్షేమాయ పునరాగమనాయ చ. నేను చెప్తే అన్ని మాటలు కదమ్మా. చిన్నగా ఉంటుంది నీకు ఇస్తారు ఒక్క నిమిషం. నాయనతో ఓం గణానాం త్వా గణపతిగం భవామహే కవిం కవీనాముపవశ్యవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనిశృణ్వన్నోతిభిः శ్రీదసాదనం మహాగణాధిపతయే నమః. మూడు 3 times. ఓం శతమానం భవతి శతాయ పురుషः శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. ఇష్టకామ్యార్థఫలసిద్ధిరస్తు సకల విద్యా పారంగత సిద్ధిరస్తు తథాస్తు. ఓం హిరణ్యపాత్రం మదోత్పూర్ణం దదాతే మధుర్యోసానేతి ఏకదా బ్రహ్మణోపారసే ఏకదవ్యదమానః యస్తేజో దదాతి. శతమానం భవతి శతాయ పురుషः శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. శ్రీ మహాగణపతి సరస్వతి దేవతా ప్రసాద పరిపూర్ణతా ఫలసిద్ధిరస్తు తథాస్తు. ఇది ప్రసాదం మీకు ఎంతకాలం తీసుకోండి, తర్వాత కూర్చోండి.